अभिवादये अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य आन्ध्रप्रदेश तमिलनाडु राज्ययोः यात्रां कुर्यात्। श्री सत्यसाई बाबा वर्यस्य शतवर्षपूर्तिसमारोहे असौ भवेत् सम्मिलितः। प्राकृतिक कृषि शिखर सम्मेलनस्य च कुर्यात् शुभारम्भं। सहैव 9 कोटिसंख्याकेभ्यः कृषकेभ्यः कृषक निधि योजनायाः अन्तर्गतं 21 क्रमिकाणि देयकानि अपि प्रदद्यात् असौ। पटना इत्यत्र चितः भवेत् भाजपा अथ जेडीयू इत्यनयोः विधायकदलस्य नेता। राष्ट्रियजनतान्त्रिकसंयुत्याः संयुक्तोपवेशनमपि अद्य एव। घटकदलानां मन्त्रिपदसम्बद्धं सूत्रमपि अस्ति सिद्धम्। बिहार राज्ये श्वः नूतनस्य प्रशासनस्य शपथग्रहणं। नीतीशकुमारः गान्धीमैदान इत्यत्र सज्जताः समीक्षितवान्। प्रधानमन्त्रिणं मोदिनं समेत्य राष्ट्रियजनतान्त्रिकसंयुत्याः सर्वेभ्यः वरिष्ठनेतृभ्यः आमन्त्रणम्। डेफलिम्पिक्स प्रतियोगितायां भारतीयलक्ष्यवेधकैः पुनः रचितः इतिहासः। धनुष श्रीकान्तः अथ माहित सान्धु इत्येषा च स्वर्णपदकं जितवन्तौ। मोहम्मद मुर्तजा वानिया अथ कोमलः च कांस्यपदकं समर्जितवन्तौ। प्रधानमंत्री नरेंद्र मोदी भारतस्य दक्षिणवर्तिनोः महत्त्वपूर्णयोः आन्ध्रप्रदेश तमिलनाडु राज्ययोः यात्राम् अद्य कुर्यात्। एतस्मिन् यात्राक्रमे कृषिं कृषकविकासं च समेत्य आध्यात्मिकमपि चिन्तनं जायेत। प्रधानमंत्री पूर्वं तु कोयम्बटूरे प्राकृतिक कृषि शिखर सम्मेलनस्य उद्घाटनं कुर्यात्। अथ 9 कोटिसंख्याकेभ्यः कृषकेभ्यः 18 सहस्रकोटिरूप्यकात्मकस्य प्रधानमंत्री कृषकनिधेः 21 क्रमिकाणि देयकानि प्रदद्यात्। ततः च पुट्टपर्थी इत्यत्र प्रधानमंत्री नरेंद्र मोदी श्री सत्यसाई बाबा वर्यस्य शतवर्षपूर्तिसमारोहे सम्मिलितः भवेत्। तत्र च असौ एकं स्मारकनाणकं प्रैषचिटिकायुगलं च प्रकाशयेत्। रशिया देशस्य राष्ट्रपतेः सहयोगी अथ रशियन समुद्री बोर्ड इत्यस्य अध्यक्षः निकोलाई पात्रुशेव इत्यसौ नवदिल्ल्यां प्रधानमन्त्रिणं नरेंद्र मोदिनम् अमिलत्। एतं मेलनक्रमम् आलक्ष्य प्रधानमंत्री मोदी एक्स इति जनसञ्चारपटले लिखितवान्। निकोलाई पात्रुशेव इत्यस्य स्वागतं कृत्वा मया प्रसन्नता अनुभूता। आवां समुद्रक्षेत्रे सहयोगसम्बन्धिनीं चर्चां कृतवन्तौ। चर्चायां च सम्पर्ककौशलविकास जलपोतनिर्माणादिषु विविधेषु प्रकरणेषु सहयोगपराः विषयाः अवसरत्वेन प्रतिपादितं गताः। बिहार विधानसभा निर्वाचने एनडीए इत्येतस्यै संयुत्यै मिलितस्य प्रचण्डविजयस्य अनन्तरं पटनानगरे भाजपा अथ जेडीयू इत्यनयोः विधायकदलस्य नेता अद्य चितः भवेत्। अथ राष्ट्रियजनतान्त्रिकसंयुत्याः संयुक्तोपवेशनमपि अद्य एव भवेत्। तावत् एतस्मिन् उपवेशने घटकदलानां मन्त्रिपदसम्बद्धं सूत्रमपि सिद्धं भवेत्। अवधातव्यमस्ति यत् बिहारराज्यस्य पटनानगरस्य गान्धीमैदान इत्यत्र श्वः नूतनस्य प्रशासनस्य शपथग्रहणसमारोहः भविष्यति। एतस्मिन् क्रमे नीतीशकुमारः बिहारराज्यस्य मुख्यमन्त्रिपदाय शपथवचनं स्वीकुर्यात्। शपथग्रहणसमारोहार्थं प्रधानमन्त्रिणं मोदिनं समेत्य राष्ट्रियजनतान्त्रिकसंयुत्याः सर्वेभ्यः वरिष्ठनेतृभ्यः आमन्त्रणं प्रेषितमस्ति। नवदिल्ली स्थिते रेलभवने केंद्रीय मंत्री अश्विनी वैष्णवः सीमेंट ट्रांसपोर्टेशन इत्येतस्मै परिवहनक्षेत्राय रेलवे रिफॉर्म्स इत्येतस्याः परिष्करणसम्बद्धायाः योजनायाः उद्घाटनं कृतवान्। एतस्मिन् अवधौ रेलमन्त्री अश्विनी वैष्णवः अकथयत् यत् रेलविभागेन उत्थापितेन अनेन हि महत्त्वपूर्णपदक्षेपेण सीमेंट ट्रांसपोर्टेशन इत्येतस्मिन् क्षेत्रे सर्वाधिकं परिवर्तनम् आयास्यति इति।
तावत् केन्द्रीय मंत्री अश्विनी वैष्णवः विगतेषु केषुचित् वर्षेषु रेल विभागे जातानि प्रगतिशीलानि परिवर्तनानि अपि विज्ञापितवान्। असौ अवदत् यत् रेल विभागे सर्वविधानि कार्याणि वैद्युदाण्विकप्रयोगपराणि जातानि इति। हाल में 3 या 4 किलोमीटर पर डे के रेट से कंस्ट्रक्शन होता था। आज 13-14 किलोमीटर्स पर डे के हिसाब से रेलवे ट्रैक्स का कंस्ट्रक्शन हो रहा है। ऑलमोस्ट 14 किलोमीटर्स पर डे क्रॉस कर रहा है। ऑलमोस्ट 100% इलेक्ट्रिफिकेशन हो गया है रेलवे के नेटवर्क का। थोड़ा बहुत जो बचा है वो भी कंटिन्यूसली चल ही रहा है। 1300 स्टेशंस को कंप्लीटली रीडेवलप किया जा रहा है, रिकंस्ट्रक्ट किया जा रहा है, जिसमें शहर के दोनों हिस्से जुड़ सके। पिछले साल हम लोग वर्ल्ड की सेकंड लार्जेस्ट रेलवे हुए फ्रेट कैरिंग में। बाय we surpassed United States of America and we became the second largest freight carrying railway at 1.6 billion tons. केन्द्रीय कृषक कल्याण मंत्री शिवराज सिंह चौहानः उक्तवान् यत् प्रशासनं देशस्य कृषकाणां कल्याणपराणि कार्याणि एव समाश्रित्य कृषिसम्बद्धाः सर्वविधाः सहभागिताः करिष्यति। तावत् एतस्मिन् क्रमे प्रशासनस्य प्राथमिकता अस्ति यत् कृषकाणाम् आये वृद्धिः भवेत्। एतदर्थं च विकासोन्मुखमार्गदिशि सततं कार्यं भवेत्। नवदिल्ल्यां कृषकसम्मानकार्यक्रमं सम्बोधयन् केन्द्रीयमन्त्री अग्रे इतोपि कथितवान् यत् अस्माकं देशस्य कृषकाः देशेन साकम् एव विश्वस्य अपि खाद्यावश्यकताः सम्पूरयितुं समर्थाः सन्ति। अवधातव्यं यत् एतस्मिन् कार्यक्रमे समग्रदेशस्य प्रगतिशीलेभ्यः अथ नवाचारयुतेभ्यः कृषकेभ्यः सम्माननमपि प्रदत्तं गतम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या ह्यः नवदिल्ल्याः विज्ञानभवने 10 श्रेणीषु 46 संख्याकेभ्यः विजेतृभ्यः गतवर्षस्य 6ठं राष्ट्रियजलपुरस्कारम् अथ जलसञ्चयजनसहभागितापुरस्कारं प्रदत्तवती। एतेषु चितेषु पुरस्कारेषु श्रेष्ठराज्यस्य पुरस्कारः महाराष्ट्रराज्याय प्रदत्तं गतः। अपरत्र श्रेष्ठस्य जनपदस्य पुरस्कारः छत्तीसगढ़राज्यस्य राजनन्दग्रामाय प्रदत्तं गतः। राष्ट्रियजलपुरस्कारसम्बद्धे एतस्मिन् कार्यक्रमे जलशक्तिमन्त्री CR पाटिलः अपि उपस्थितः आसीत्। तावत् कार्यक्रमे राष्ट्रपतिवर्या सीमितमात्रायां पेयजलस्य उपस्थितिम् अथ तस्य संरक्षणं निध्याय समस्तविश्वं सञ्चेतितवती। अनया कथितं यत् जलस्य उचितोपयोगस्य अपेक्षा अस्ति, एवं च अस्माकं देशाय इदम् आवश्यकम् अपि अस्ति। धरती पर उपलब्ध कुल जलराशि में से फ्रेश वाटर यानी मीठा पानी केवल 2.5% है। उसमें भी केवल 1% ही मानव समुदाय को उपलब्ध हो पाता है। जल का सक्षम उपयोग एक वैश्विक अनिवार्यता है। हमारे देश के लिए जल का सक्षम उपयोग और भी अधिक आवश्यक है, क्योंकि हमारे देश की जनसंख्या की दृष्टि से हमारे जल संसाधन बहुत सीमित है। प्रति व्यक्ति जल की उपलब्धता भी एक बड़ी चुनौती में झेल रहे हैं। अनुक्रमं तावत् राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या एतस्मिन् 6ठे राष्ट्रियजलपुरस्कारवितरणसमारोहे विजेतृभ्यः वर्धापनानि प्रदत्तवती। एतस्मिन् अवसरे राष्ट्रपतिवर्या ऋग्वेदे उल्लिखितस्य जलमहत्त्वस्य उल्लेखं कृत्वा जलसंरक्षणाय अथ प्रबन्धनाय पुरस्कारविजेतॄणां प्रयासान् प्रशंसितवती। आज पुरस्कार प्राप्त करने वाले सभी व्यक्तियों और संस्थानों को मैं बहुत बहुत बधाई देती हूँ। जल के महत्व को समझाने के लिए हजारों वर्षों पहले हमारे पूर्वजों ने ऋग्वेद में कहा था, ओप्सु अंतो अमृतम, अर्थात जल में अमृत विद्यमान है। अमृत के समान अमूल्य जल संसाधन के संरक्षण और प्रबंधन में योगदान के लिए इन पुरस्कार विजेताओं की जितना भी प्रशंसा की जाए कम है। केंद्रीय स्वास्थ्य मंत्री JP नड्डा इत्येषः नवदिल्ल्यां एंटी माइक्रोबियल रेजिडेंस 2.0 इत्येतत् अवलम्ब्य राष्ट्रियकार्ययोजनायाः शुभारम्भं कृतवान्। एषा योजना स्वस्थदृष्टिकोणस्य अन्तर्गतं एंटी माइक्रोबियल
रेजिस्टेंस AMR इत्येतस्य अपसारणदिशि बृहत्तमः पदक्षेपः अस्ति। अनया हि योजनया मानवेषु पशुपर्यावरणादिषु च रोगाणाम् उपशमनाय अथ औषधीनां प्रभाविप्रयोगार्थं बलं प्रदास्यते इति। श्रीरामजन्मस्थल्याम् अयोध्यानगर्यां स्थिते भव्ये श्रीराममन्दिरे एतस्य मासस्य 25 दिनाङ्के ध्वजवन्दनसमारोहः समायोज्येत। तावत् अस्मिन् रामजन्मभूमिपरिसरे एतत् ऐतिहासिकम् आयोजनम् अवलम्ब्य सर्वविधसज्जताः स्वीये अन्तिमे सोपाने जायमानाः सन्ति। एतन्मध्ये मन्दिरस्य सर्वेषु स्थलेषु सुरक्षाव्यवस्थाः सुदृढाः कृताः सन्ति। पूर्वाभ्यासः अपि तत्र जायमानः अस्ति। श्रीरामस्य भव्ये दिव्ये च एतस्मिन् मन्दिरे विशेषपूजार्थं रूपरेखा प्रारूपादिसुविधाः प्रशासनेन कृताः सन्ति, येन सर्वं समुचितविधिना सम्पन्नं भवेत्। जापान देशस्य टोक्यो नगरे प्रवर्तमानायां डेफलिम्पिक्स प्रतियोगितायां भारतीय लक्ष्यवेधकैः पुनः इतिहासः रचितः। धनुष श्रीकान्तः अथ माहित सांधु इत्येषा च स्वर्णपदकं तत्र जितवन्तौ। मोहम्मद मुर्तजा वानिया अथ कोमलः च कांस्यपदकं तत्र समर्जितवन्तौ। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।